ब्रह्मणां ब्रह्मणस्पते वदे ब्रह्मणो ब्रह्मणां ब्रह्मणां ब्रह्मणस्पते ब्रह्मणस्पते वदे ब्रह्मणो ब्रह्मणस्पत आवदे ब्रह्मणो ब्रह्मणस्पत पत आवदे पत आनोध आवदे पत आनः आनोध आनः शृण्वन् शृण्वन् आनः शृण्वन् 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 आनः शृण्वन् नोतिभिः शृण्वन् आनः शृण्वन् नोतिभिः शृण्वन् नोतिभिः शृण्वन् शृण्वन् नोतिभिः सीदसि नोतिभिः शृण्वन् शृण्वन् नोतिभिः सीदा नोतिभिः सीदसि नोतिभिः सीदसादनकुं सादनकुं सीदोतिभिः सीदसादनम् नोतिभिर्ज्योतिभिः सीदसादनकुं सादनकुं सीदसीदसादनम् सादनमिति सादनम् ॐ शतमानं भवति शतायुः पुरुषस्य तेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति संपूर्ण गणपति अनुग्रह सिद्धिरस्तु। महाकाली महालक्ष्मी महासरस्वती राजराजेश्वरी चंडिका चामुंडेश्वरी आदि पराशक्ति